अथ पञ्चमोऽध्यायः। श्रीशुक उवाच। द्वारेद्युनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधं शतोपसृत्याच्युतभावशुद्धः प्रपच्यशौशील्यगुणाभितृप्तः। विदुर उवाच। सुखाय कर्माणि करोति लोको न तैः सुखं वान्यदुपारमं वा विन्देत भूयस्तत एव दुःखं यदत्र युक्तं भगवान् वदेन्नः। जनस्य कृष्णाद्विमुखस्य दैवाद् अधर्मशीलस्य सुदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य। तत्साधुवर्यादिशवर्त्मशम्नः संराधितो भगवान् येन पुंसां हृदि स्थितो यच्छति भक्तिपूते ज्ञानं स तत्त्वाधिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्त्रो भगवांस्त्रधीशः। यथा ससर्जाग्र इदं निरीहः संस्थाप्य वृत्तिं जगतो विधत्ते यथा पुनः स्वेक इदं निवेश्य शेते गुहायां सनिवृत्तवृत्तिः। योगेश्वराधीश्वर एक एतद् अनुप्रविष्टो बहुधा यथासीत् क्रीडन् विधत्ते द्विजगोऽसुराणां क्षेमाय कर्माण्यवतारभेदैः। मनो न तृप्यत्यपि शृण्वतां नः शुश्लोकमौलैश्चरितामृतानि यैस्तत्त्वभेदैरधिलोकनाथो लोकान् लोकान् सह लोकपालान् अचिक्लृपद्यत्र हि सर्वसत्त्व निकायभेदोऽधिकृतः प्रतीतः। येन प्रजानामुत आत्मकर्म रूपाभिधानं सविधां व्यधत्त नारायणो विश्वसृडात्मयोनि रेतच्च नो वर्णय विप्रवर्य। परावरेषां भगवन्व्रतानि श्रुतानि मे व्यासमुखादभीक्ष्णम् अतृप्नुमशुल्लसुखावहानां तेषामृते कृष्णकथामृतौघात् कस्तृप्नुयात्तीर्थपदोऽभिधानात् सत्रेषु वः सूरिभिरीड्यमानात्। यः कर्णनाडीं पुरुषस्य यातो भवप्रदां गेहरतिं छिनत्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापि ते भारतमाह कृष्णः। यस्मिन् नृणां ग्राम्यसुखानुवादैर्मतिर्गृहीतानुहरेः कथायां सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः। हरेः पदानुस्मृतिनिर्वृतस्य समस्तदुःखात्ययमाशु धत्ते ताञ्छोच्य शोच्यानविदोऽनुशोचे हरेः कथायां विमुखानघेन। शृणोति देवो निमिषस्तु येषाम् आयुर्वृथावादगतिस्मृतीनां तदस्य कौशारवशर्मदातुर्हरेः कथामेव कथासुसारम् उद्धृत्य पुष्पेभ इवार्तबन्धो शिवाय नः कीर्तयतीर्थकीर्तेः। स विश्वजन्मस्थितिसंयमार्थे कृतावतारः प्रगृहीतशक्तिः चकारकर्माण्यतिपूरुषाणि यानीश्वरः कीर्तयतानि मह्यम्। श्रीशुक उवाच। स एवं भगवान् पृष्टः क्षत्रकौशारविर्मुनिः पुंसां निःश्रेयसार्थेन तमाह बहुमानयन्। मैत्रेय उवाच। साधु पृष्टं त्वया साधु लोकान् साध्वनुगृह्णता कीर्तिं वितन्वता लोके आत्मनो दोक्षजात्मनः। नैतच्चित्रं त्वयि क्षत्तर्बादरायणवीर्यजे गृहीतोऽन्यन्यभावेन यत्त्वया हरिरीश्वरः। माण्डव्यशापाद् भगवान् प्रजासंयमनो यमः भ्रातुः क्षेत्रे वजिष्यायां जातः सत्यवतीसुतात्। भवान् भगवतो नित्यं सम्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादिशद्भगवान् व्रजन्। अथ ते भगवल्लीला योगमायोपबृंहिताः विश्वस्थित्युद्भवान्तार्थाः वर्णयाम्यनुपूर्वशः। भगवानेक आसेदम् अग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मा नानामत्युपलक्षणः। स वा एष तदा द्रष्टा नापश्यदृश्यमेकराट् मेने सन्तमिवात्मानं सुप्तशक्तिरसुप्तदृक्। सा वा एतस्य सन्द्रष्टुः शक्तिः सदसदात्मिका माया नाम महाभाग ययेदं निर्ममे विभुः। कालवृत्त्यानुमायायां गुणमय्यामधोक्षजः पुरुषेणात्मभूतेन वीर्यमाधत्तवीर्यवान्। ततो भवन् महत्तत्त्वम् अव्यक्तात् कालचोदितात् विज्ञानात्मात्मदेहस्थं विश्वं व्यञ्जस्तमोऽनुदः। सोऽप्यंशगुणकालात्मा भगवद्दृष्टिगोचरः आत्मानं व्यकरोदात्मा विश्वस्यास्य शिशिक्षया। महत्तत्त्वाद्विकुर्वाणाद् अहं तत्त्वं व्यजायत कार्यकारणकर्त्रात्मा भूतेन्द्रियमनोमयः वैकारिकस्तेजसश्च तामसश्चेत्यहं त्रिधा। अहं तत्त्वादिकुर्वाणान् मनोवैकारिकादभूत् वैकारिकाश्च ये देवा अर्थाभिव्यञ्जनं यतः तेजसानिन्द्रियाण्येव ज्ञानकर्ममयानि च
तामसो भूतसूक्ष्मादिर्यतः खं लिङ्गमात्मनः कालमायांशयोगेन भगवद्वीक्षितं नभः नभसोऽनुसृतं स्पर्शं विकुर्वन्निर्ममे निलम् अनिलोऽपि विकुर्वाणो नभसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् अनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्बो रसमयं कालमायांशयोगतः ज्योतिषाम्भोऽनुसंसृष्टं विकुर्वद्ब्रह्मवीक्षितं महिं गन्धगुणामाधात् कालमायांशयोगतः भूतानां नभ आदीनां यद्यद्भव्यावरावरं तेषां प्राणुसंसर्गात् यथासङ्ख्यं गुणान् विदुः एते देवाकला विष्णोः कालमायांशलिङ्गिनः नानात्वात्स्वक्रियानीशाः रोचुः प्राञ्जलयो विभुं देवा ऊचुः नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोञ्जसोरु संसारदुःखं भैरुक्षिपन्ति धातुर्यदस्मिन् भव ईश जीवास्तापत्रयेणोपहता न शर्म आत्मल्लभन्ते भगमस्तवाङ्घ्रिच्छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीढैश्छन्दः सुपर्णैरशयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संरज्यमाने हृदयेवधाये ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेऽङ्घ्रिसरोजपीठं विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यत्सानुबन्धे सति देहगेहे ममाहमित्यूढ दुराग्रहाणां पुंसां सुदूरं वसतोऽपि पुर्यां भजेम तत्ते भगवन्पदाब्जं तान् वह्य सद्वृत्तिभिरक्षिभिर्ये पधारितान्तर्मनसः परेश अथोऽनुपश्यन्त्युरुगाय नूनम् एते पदन्यासविलासलक्ष्म्याः पानेन ते देवकथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वीयुरकुण्ठधिष्ण्यं तथा परे चात्मसमाधियोग बलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीराः पुरुषं विशन्ति तेषां श्रमः स्यान्न तु सेवया ते तत्ते वयं लोकस्य शिक्षयाद्य त्वयानुसृष्टास्त्रिभिरात्मभिः स्म सर्वे वियुक्ताः स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेते यावद्बलिं तेजहरामकाले यथा वयं चान्नमदाम यत्र यथोभयेषां त इमे हि लोका बलिं हरन्तोन्न वदन्त्यनूहाः त्वं नः सुराणामसि सान्वयानां कूटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ एतस्त्वजायां कविमादधेजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणाम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 5मोऽध्यायः। श्रीकृष्णार्पणमस्तु।